इयम् आकाशवाणी देहली संस्कृतसौरभम् इति कार्यक्रमान्तर्गते श्रूयताम् यस्य विषयः दुर्लभशास्त्राणां संरक्षणं संवर्धनं च। अत्र तावत् अहं श्री राजेश कुमार गुर्जरः मया सह डॉक्टर पीताम्बर पौडेल महोदयस्य भेटवार्ता। शास्त्राणि इत्यनेन आदौ वयं विचारयामः शास्त्राणि इत्यनेन किम् अभिमतम् इति। शास्त्राणि इत्युक्ते यथा शास्त्रेषु बहुषु तत्र विद्यमानेषु वाक्येषु वयं पश्यामः, शास्त्रं तदेव भवितुम् अर्हति यत् लोकान् शास्ति। नाम यद् तादृशं शासकं भवति येन शासकेन अयमन्यः इति पक्षपातः नैव क्रियते, तदेव शास्त्रं। यथा शास्त्रम् इत्युक्ते वेदः। वेदे सत्यं वद, धर्मं चर इत्यादीनि वाक्यानि श्रूयन्ते। तत्र सत्यं वद इत्यनेन यद् उपदिष्टं यत् शासनं तद् अनेन सत्यं वक्तव्यम्, अनेन न उच्यते चेदपि चलति इत्यादिकं तत्र अस्माभिः चिन्तयितुं नैव शक्यते। अतः पक्षपातरहितं यद्भवति तदेव शासकं भवितुम् अर्हति। अतः तादृशस्य वेदस्य अथवा वेदोक्तविषय विचारकाणां विद्याशाखानाम् एव शास्त्रत्वं। तान्येव शास्त्राणि। यथा वेदाङ्गत्वेन प्रसिद्धानि व्याकरणादीनि तस्य वेदस्य अङ्गत्वेन शास्त्रत्वं भजन्ते। तद्वदेव वेदे शास्त्रे यः विषयः विचारितः मोक्षाख्यः स एव विषयः तत्र दर्शनेषु विचारितः इति कारणेन तेषां शास्त्रत्वं नाम दर्शनानां शास्त्रत्वं। दर्शनान्यपि शास्त्राणि लोके प्रसिद्धानि। अतः शास्त्रम् इत्युक्ते तत् यत् पक्षपातरहितं सर्वशासकं भवति तदेव शास्त्रं। तत् कदापि दोषयुक्तं भवितुं नार्हति। अत एव जनैः तत् सर्वदा अनुपालितं स्मृतञ्च। अत्र शास्त्रं किमिति सुष्ठु विचारितं। तत्र दुर्लभानि शास्त्राणि कथम् इति एवं च कानि एतानि दुर्लभानि शास्त्राणि इति किञ्चित् विचार्यताम्। दुर्लभानि शास्त्राणि इत्युक्ते दुर्लभं नाम यत् प्राप्तुं केचन क्लेशाः अस्माभिः अनुभूयन्ते। तत्र सर्वाण्यपि शास्त्राणि दुर्लभान्येव। यतोहि शास्त्रम् अनायासेन ज्ञातुं नैव शक्यन्ते। अतः सर्वाण्यपि शास्त्राणि दुर्लभान्येव। यथा व्याकरणं शास्त्रं यदि केनचित् पठनीयं तर्हि तत् शास्त्रं गुरुमुखाद् एव पठनीयं भवति। अत एव सर्वेषामपि शास्त्राणां दुर्लभत्वं भवत्येव। अतः सर्वाण्यपि शास्त्राणि दुर्लभानि। तर्हि एतेषां दुर्लभशास्त्राणाम् एवं च संस्कृतेश्च कः सम्बन्धः इति किञ्चित् प्रकाश्यताम्। शास्त्राणि इत्युक्ते वस्तुतः ज्ञानरूपाण्येव शास्त्राणि। यस्मिन् अधिकरणे ज्ञानं भवति तदेव शास्त्रम्। अतः तत् ज्ञानं केनचित् साधनेन लोकाय अर्पितं स्यात्, तच्च साधनं भवति संस्कृतम्। अत एव भवन्तः पश्यन्तु, सर्वाण्यपि शास्त्राणि लोके यान्यपि वर्तन्ते तानि सर्वाण्यपि संस्कृतभाषायामेव वर्तन्ते। अतः संस्कृतस्य शास्त्रस्य च तादृशम् ऐक्यमस्ति यत् तावत् अस्माभिः कदापि निवारयितुं नैव शक्यते। अतः यदा शास्त्रं पठनीयं तदानीं संस्कृतम् अवश्यं ज्ञेयम्। संस्कृतज्ञानेन विना शास्त्रस्य कदापि ज्ञानं न सम्भवम्। अत एव अद्यत्वे भवन्तः पश्यन्तु, ये वैज्ञानिकाः ये वा तकनीकीशास्त्रेषु आधुनिकविद्याशाखासु अत्यन्तं निपुणाः तेऽपि तावत् संस्कृतभाषां पठितुं बहुत्र प्रवर्तन्ते। यतोहि अस्माकं या ज्ञाननिधिः अस्ति शास्त्रेषु सा तावत् अस्माभिः तदानीमेव प्राप्तुं शक्यते यदा अस्माभिः संस्कृतं ज्ञायते। संस्कृतं नाम अत एव दैवी वाक्। यतोहि दैवी वाक् इत्युक्ते तत्र किमपि अबद्धं, किमपि असङ्गतं, किमपि अवद्यं न भवति। सर्वथापि तज्ज्ञानमेव भवति। अत एव ज्ञानस्य विषये तावत् गीताचार्यः वदति, कृष्णः न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। अतः तादृशस्य अत्यन्तं पवित्रस्य ज्ञानस्य तावत् अस्माभिः सम्पादनार्थम् अस्माभिः संस्कृतं, संस्कृतभाषा अवश्यं ज्ञेयम्।
अतः संस्कृतस्य सम्बन्धः शास्त्रैः सह एवमस्ति यस्य कदापि निवारणं केनापि प्रकारेण कर्तुं न केनापि अस्मिन् जगति शक्यते। तर्हि अनेन सम्बन्धेन अस्माभिः इदं ज्ञायते यत् भारतस्य प्रतिष्ठे द्वे संस्कृतं संस्कृतिस्तथा। अतः भारतीयशास्त्राणां संस्कृतेश्च अयं सम्बन्धः कदापि विच्छेदयितुमेव न शक्यते। तर्हि एतेषां दुर्लभशास्त्राणाम् अस्माभिः संरक्षणं कथं कर्तुं शक्यते इति उच्यताम्। वस्तुतः शास्त्राणां संरक्षणं, दुर्लभानां सर्वेषामपि शास्त्राणां संरक्षणम् आधुनिकयुगे अनेकैः प्रकारैः कर्तुम् अस्माभिः शक्यते। यथा अद्यत्वे डिजिटलैजेशन् इति उच्यते, नाम यान्यपि शास्त्राणि अस्माकं सविधे वर्तन्ते तेषां सर्वेषामपि शास्त्राणां डिजिटल् रूपेण स्थापनम्। एकः कोशः निर्मेयः, तस्मिन् कोशे सर्वेपि ग्रन्थाः संस्थापनीयाः। यथा अद्यत्वे आर्कैव् इत्यादिकम् अस्माभिः बहुत्र अनुभूयते। तस्य कथम् उपयोगः अस्माभिः क्रियते इत्युक्ते, एकः छात्रः कक्षायाम् उपविष्टः सन् यदि गुरुः किञ्चित् तावत् वाक्यं पृच्छति अथवा शास्त्रान्तरस्य कस्यचित् विषयस्य तत्र प्रस्तुतिः आवश्यकी, तर्हि सः साक्षात् गत्वा तं कोशम् उद्घाट्य तत्र अयं ग्रन्थः इति सः तं ग्रन्थं निष्कास्य तस्मात् ग्रन्थात् सः विषयं वक्तुं प्रभवति। यथा अद्यत्वे अनेके तत्र एप्लिकेशन्स् वर्तन्ते, येषु यथा अष्टाध्यायी एकम् एप्लिकेशन् भवति, तद्वद् अनेकानि एप्लिकेशन्स् तत्र वर्तन्ते, यैः द्वारा जनैः तावत् संरक्षितस्य शास्त्रस्य ज्ञानं तावत् क्रियते। अतः संस्कृतसंरक्षणस्य अनेकेषु उपायेषु एकः अयम् उपायः। अपरः कश्चन उपायः कः भवितुमर्हति इत्युक्ते, यत् शास्त्रमस्ति दुर्लभं तत् शास्त्रं गुरुमुखात् एव जनेन तावत् ज्ञेयं, नो चेत् तस्य शास्त्रस्य महत्त्वमेव न भवति। अत एव वेदस्याध्ययनं सर्वं गुरवध्ययनपूर्वकम् इति तावत् मीमांसादिषु शास्त्रेषु सर्वत्र उच्यते। यतोहि वेदः एव अत्र तावत् शास्त्रम् इति उच्यते, अत एव वेदस्याध्ययनम् इति तत्र उक्तम्। वस्तुतः वेदस्य अध्ययनम् इत्युक्ते शास्त्राणां सर्वेषाम् अध्ययनं गुरुमुख अध्ययनपूर्वकमेव सम्पादनीयम्, नो चेत् तज्ज्ञानं कदाचित् अवद्यं स्यात्, कदाचित् दोषयुक्तं स्यात्। अतः गुरुमुखात् एव अध्येयम्। अत एव दुर्लभं शास्त्रम् इति तदर्थमेव उच्यते, यत् ज्ञानम् अस्माभिः स्वयमेव ज्ञातुं कदापि न शक्यते। अतः आधुनिकयुगे आधुनिकैः प्रकारैः यत् शास्त्रम् अत्यन्तं दुर्लभं, या ज्ञाननिधिः अत्यन्तं दुर्लभा, सा तावदस्माभिः संरक्षयितुम् अनेकैः प्रकारैः शक्यन्ते। तेषु केचन एव प्रकाराः अत्र उक्ताः मया। तर्हि एतावता अस्माभिः विचारितं यत् संस्कृतसम्बद्धस्य शास्त्रस्य संरक्षणं विधेयमिति, परन्तु अस्मिन् काले दृश्यते संरक्षितस्य शास्त्रस्य तावत् अध्ययनम् अध्यापयितुं च तथा गुरूणाम् एवं च तादृश छात्राणामपि अभावः अस्माभिः दृश्यते। अतः अयम् अभावः कथं दूरीकर्तुं शक्यते, एवं च संस्कृतिसम्बद्धानां दुर्लभशास्त्राणाम् आधुनिकयुगे कथं संवर्धनं कर्तुं शक्यते इति। तत्र संवर्धनं तेषां संरक्षितानां शास्त्राणां कथम् इत्युक्ते, वस्तुतः प्रचारः एव कर्तव्यः। प्रचारः भवति चेत् स्वयमेव प्रसारः भवति। प्रचारार्थं किम् आवश्यकम् इत्युक्ते, शास्त्रेषु विद्यमानानां विषयाणां यदा वयं बहिः प्रकाशनं कुर्मः तदानीमेव तस्य प्रसारः अपि सम्भवम्। यथा शास्त्रेषु अनेके विषयाः उक्ताः। यथा एकम् आभाणकमस्ति, पदं हि सर्वत्र गुणैर्निधीयते इति। नाम यत्किमपि पदं यत्किञ्चित् भवता प्राप्तं, यत्किञ्चित् भवतां महत्त्वमस्ति तद् भवद् गुणाधीनमेव भवति इति तावत् शास्त्रं क्वचित् वक्ति, क्वचित् काव्ये इदं वाक्यं श्रूयते। अस्य यदि अर्थः जनैः सम्यक् ज्ञायते चेत् जनाः इतस्ततः किञ्चित् कृत्वा किमपि न सम्पादयन्ति। सर्वं तावत् यत्किमपि महत्त्वं यत्किमपि पदं ते तावत् प्राप्नुवन्ति तत् तेषां गुणैरेव प्राप्नुवन्ति, गुणद्वारा एव प्राप्नुवन्ति। अतः तादृशस्य शास्त्रस्य यद् अत्यन्तं दुर्लभं तस्य संवर्धनं तदानीमेव सम्भवं यदा तत्रत्याः विषयाः जनेभ्यः उच्यन्ते। इदं तावत् शास्त्रेषु उक्तमस्ति, इदम् अस्माकं शास्त्रे श्रूयते। तस्य अभिप्रायः कः इत्युक्ते, यत् तद् ज्ञानमस्ति तद् शास्त्रेष्वेव भवितुम् अर्हति। अतः तादृशं शास्त्रं भवता पठनीयं, भवद्भिः सर्वैः तादृशं शास्त्रं तत्र अनुभोक्तव्यं, तस्य शास्त्रस्य ज्ञानं भवता सम्पाद्यम्। अतः अस्माकं कश्चन प्रयासः भवेत्,
येन तावत् संस्कृतस्य संवर्धनं भवेत् इत्युक्ते तत्र अनेकेषु राज्येषु अनेकेषु स्थलेषु संस्कृतपारम्परिकपाठशालाः निर्मातव्याः, उद्घाटनीयाः। यदा अद्यत्वे भारतीयज्ञानपरम्परा रूपं तावत् एकं किञ्चित् श्रूयते, तत्र यथा पाठशालायां छात्रेभ्यः गुरुमुखात् संस्कृतग्रन्थानां पङ्क्तीनां यथा रटनम् अथवा ज्ञानप्रदानं भवति, तदानीं तावत् तत्रत्याः विषयाः बहिरागच्छन्ति। यदा बहिरागच्छन्ति तदानीमेव किल संवर्धनं, शास्त्रस्य संवर्धनं, विद्याशाखायाः संवर्धनम् इत्युक्ते बहुभ्यः जनेभ्यः तद् ज्ञानं भवति चेत् स्वयमेव तस्य संवर्धनं भवति। अतः पाठशाला इत्यादिकम् अथवा ग्रन्थानां मूलपङ्क्तीनां पाठनादिकम् एतत् सर्वं तावत् संस्कृतदुर्लभशास्त्राणां संवर्धनार्थम् अत्यन्तम् उपयुक्तं भवति इति अस्माकं तावत् अभिप्रायः। तर्हि एतावता अस्माभिः सुष्ठु विचारितं शास्त्रं किं, तत्र दुर्लभानि शास्त्राणि कानि, एवं शास्त्राणां संस्कृतेश्च कः सम्बन्धः, तथा च एतेषां दुर्लभशास्त्राणां संवर्धनं संरक्षणं कथं भवेत्। तर्हि एतादृशसंरक्षितस्य संवर्धितस्य च शास्त्रस्य यत् फलं भवति तस्य आधुनिकयुगे कथम् अस्माभिः समन्वयः कर्तुं शक्यते इति। वस्तुतः शास्त्राणां फलम् इत्युक्ते विवेकज्ञानमेव फलम्। जनाः विवेकवन्तः स्युः। अद्यत्वे भवन्तः समाजे पश्यन्तु, कश्चन किमपि करोति, कश्चन किञ्चित् अबद्धं करोति, कश्चन किमपि न जानाति, कश्चन किमपि बहु जानाति इव प्रदर्शयति इत्यादिकं यद् अस्ति तद् वस्तुतः विवेकशून्यत्वेन तदस्ति। विवेकशून्यता जनेषु अद्यत्वे दृश्यते। यतोहि एकं ज्ञानं सम्पादयितुम् एकः बालकः अथवा बालिका तत्र पाठशालादिषु गच्छन्ति, स्कूल्स् इत्यादिषु गच्छन्ति, तेषां केवलं कथं धनार्जनं कर्तव्यम् इत्येव तेषां कृते शिक्षणं भवति। अतः तेषां विवेकः एव न भवति। केवलं धनसम्पादनं, केवलम् अहं कः इति यत् प्रतिपादनमस्ति तदेव तेभ्यः शिक्षणम् अद्यत्वे दीयते। अतः यत् फलं शास्त्राणामस्ति विवेकज्ञानं, तत् तावत् आधुनिकयुगे अत्यन्तम् उपयुक्तं। याः काः अपि समस्याः अद्यत्वे समाजे दृश्यन्ते, तेषां सर्वेषामपि तावत् समस्याविशेषाणां निवारणं केवलम् एकेनैव उपायेन सम्भवं, तदस्ति विवेकज्ञानम्। विवेकज्ञानं तु अस्माभिः सम्पादनीयमेव। विशिष्य अद्यत्वे पश्यन्तु, शास्त्राणि बहूनि वर्तन्ते, तेषु एकं शास्त्रं मीमांसाशास्त्रमिति। तत्र मीमांसाशास्त्रे बहवः न्यायाः विचारिताः। तत्र अद्यत्वे अस्माकं यत् जुडिशियल् सिस्टम् अस्ति, तत्र यदि वयं पश्यामः, मीमांसाशास्त्रेषु विद्यमानाः ये केऽपि न्यायाः वर्तन्ते ते तत्र उपयोक्तुं शक्यन्ते, उपयुज्यन्ते च, किन्तु इत्थं तत्रत्याः न्यायाः एव उपयुज्यन्ते इति वयं न जानीमः। यथा कश्चन न्यायः कपोतन्यायः इति एकः न्यायः, तत्र तस्य वयं तावत् एवं स्वरूपम् अवगच्छामः, एकदा तालिका तावत् वादनेन सर्वेपि कपोताः ततः गच्छन्ति। तद्वत् एकः यदि वर्डिक्ट् आगच्छति चेत् तद् वर्डिक्ट् सर्वेभ्यः भारते सर्वत्रापि तावत् उपयुज्यते इतिवत् सर्वेपि तत्र न्यायाः, सर्वेपि विषयाः आधुनिकयुगे अत्यन्तं समन्वयितुं योग्याः सन्ति, समन्वयाश्च सन्ति इति वयं तावत् अत्यन्तं तत्र हर्षोल्लासेन इदं वदामः। अतः इदमेव शास्त्राणां फलम्, इदमेव आधुनिकयुगे शास्त्राणां महत्त्वं, तस्य समन्वयः इति उक्त्वा अहं विरमामि। एतावता भवन्तः संस्कृतसौरभम् इति कार्यक्रमं श्रुतवन्तः। तस्य विषयः दुर्लभशास्त्राणां संरक्षणं संवर्धनं च। अनेन सह अयं कार्यक्रमः सुसम्पन्नः। धन्यवादाः। नमो नमः।